ङ्गप्रयातं चतुर्भिर्यकारैः भुजङ्गप्रयातं चतुर्भिर्यकारैः नमामीशमीशान निर्वाणरूपं विभुं व्यापकं ब्रह्मवेदस्वरूपं निजं निर्गुणं निर्विकल्पं निरीहं चिदाकाशमाकाशवासं भजेऽहम् तेस्तु गंगे गङ्गे त्वदङ्गप्रसङ्गात् भुजङ्गास्तुरङ्गा कुरङ्गाः प्लवङ्गाः अनङ्गारिसङ्गा सभङ्गा शिवाङ्गा भुजङ्गाधिपाङ्गी कृताङ्गा भवन्ति न याचे गजालीम् न वा बाजिराजिं न वित्तेषु चित्तं मदीयं कदाचित् इयं सुस्तनीमस्तकन्यस्तकुम्भा कुरङ्गी लवङ्गी दृगङ्गीकरोतु द्रुतविलम्बितमाह नभौ भरौ ननननानन नाननना शशिदिवाकरयोर्ग्रहपीडनम् द्रुतविलम्बितमाह नभौ भरौ शशिदिवाकरयोर्ग्रहपीडनं गजभुजङ्गमयोरपि बन्धनं मतिमतां च विलोक्यदरिद्रतां विधिरहो बलवानिति मे मतिः श्रुतिसुखभ्रमरस्वनगीतयः कुसुमकोमल दन्तरुचो बभुः उपवनान्तलता पवनाहतैः किसलयै सलयैरिव पाणिभिः पितुरनन्तरमोत्तर कोसलान् समधिगम्य समाधिजितेन्द्रियः दशरथः प्रशशास समेदिनीं यमवतां मवतां च धुरी स्थितः नवपलाशपलाशवनं पुरः स्फुटपराग मृदुलतान्तलतान्तमलोकयत् मृदु सुरभिं सुमनोभरैः मधुरयं मधुरैरपि कोकिला कलरवैर्मलयस्य च वायुभिः विरहिणः प्रणिहन्ति शरीरिणो विपदि हन्त सुधापि विशायते धुत कदम्बकदम्बक परागम मन्थरा धृत तुषारतुषारतिरागिणाम् प्रियतमा मरुतो मरुतो न न न न ननमययुतेयं मालिनी भोगि लोकैः सरसिजमनुविद्धं शैवले नापि रम्यं मलिनमपि हिमांशोर्लक्ष्मलक्ष्मीं तनोति इयमधिकमनोज्ञा वल्कलेनापि तन्वी किमिव हि मधुराणां मण्डनं नाकृतीनाम् अरुणजलजराजी मुग्धहस्ताग्रपादा बहल मधुपमाला कज्जलेन्दीवराक्षी अनुपतति विरावैः पत् व्याहरन्ति रजनिमचिरजाता पूर्वसन्ध्या सुतेव मनसि वचसिकाये पुण्यपीयूष त्रिभुवनमुपकार श्रेणिभिः प्रीणयन्तः परगुणपरमाणून् पर्वतीकृत्य नित्यम् निज हृदि विकसन्तः सन्ति सन्तः कियन्तः करचरण वा कायजं कर्मजं वा श्रवणनयनजं वा मानसं वा पराधम् विहितमभिहितं वा सर्वमे तत्क्षमस्व जय जय करुणाभे श्रीमहादेव शम्भो असितगिरिसमं स्यात् कज्जलम् सिन्धुपात्रे सुरतरुवर लेखनी पत्रमूर्वी लिखति यदि गृहीत्वा शारदा सर्वकालम् तदपि तव गुणानाम् ईशपारं न याति स्थूलधाराशरौघ स्तनितपटः नादः स्पष्टविद्युत्पताकः हरति करसमूहम् खशाङ्कस्य मेघो नृप इव पुर मध्ये मन्दवीर्यस्य शत्रो गुणवद गुणवद्वा कुर्वता कार्यमादौ परिणतिरवधार्या यत्नतः पण्डितेन अतिरभसकृतानाम् कर्मणामा विपत्तेर्भवति हृदय दाही शल्यतुल्यो विपाकः नाना नन नान मन्दाक्रान्ताम्बुधिरसनगैर्मोभनौ तौग गयुग्मम् कश्चित् कान्ता विरहगुरुणा स्वाधिकारात् शापे नास्तं गमितमहिमा वर्षभोग्येण भर्तुः यक्षश्चक्रे जनकतनया स्नानपुण्योदकेषु स्निग्धच्छाया तरुषु वसतिं रामगिरियाश्रमेषु धूमज्योतिः सलिलमरुतां सन्निपातः क्व मेघः सन्देशार्थाः क्व पटुकरणैः प्राणिभिः प्रापणीया इत्यौत्सुक्यादपरिगणयन् गुह्य कस्तं ययाचे कामार्ता हि प्रकृति चेतना चेतनेषु पश्चात्पुच्छम् वहति विपुलम् यधूनो त्यजस्रम् दीर्घग्रीवः स भवति खुरास्तस्य चत्वार एव शष्पाण्यत्ति प्रकीरति सकृत् पिण्डका नाम्रमात्रान् किं व्याख्यानैर्व्रजति स पुनर्दूर मेह्येहि यामः नन्वात्मानम् बहु विगणयन् आत्मनैवावलम्बे तत्कल्याणि त्वमपि नितरां मा गमः कातरत्वं कस्यात्यन्तं सुखमुपनतं दुःखमेकान्ततो वा नीचैर्गच्छत्युपरि च दशा चक्रनेमिक्रमेण मत्तौ गौ चेच्छालिनीवेदलोकैः माता रामो मत्पिता रामचन्द्रः स्वामी रामो मत्सखारामचन्द्रः सर्वस्वं मे दयालुः नान्यं जाने नैव जाने न जाने ोये शैत्यं दाहकत्वं च वहनौ तोये शैत्यं दाहकत्वं च वहनौ तापो भानौ शीत भानौ प्रसादः पुष्पे गन्धो दुग्धमध्ये च सर्पिः यत्तच्छम्भो त्वं ततस्त्वां प्रपद्ये कः कं शक्तो रक्षितुं मृत्युकाले रज्जुच्छेदे के घटम् धारयन्ति एवं लोकस्तुल्यधर्मा बनाम् काले काले छिद्यते रुह्यते च सूर्यास्वैर्यदि महसजौ सततगाः शार्दूलविक्रीडितं नानानना नानानना केयूराणि न भूषयन्ति पुरुषं हारा न चन्द्रोज्ज्वलाः न न विलेपनं न कुसुमम् नालङ्कृता मूर्धजा वाण्ये का समलङ्करोति पुरुषं या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततं वाग्भूषणं भूषणं पातुं न प्रथमं व्यवस्यति जलम् युष्मा स्वपीतेषु या नादत्ते प्रियमण्डनापि भवतां स्नेहेन या पल्लवम् आद्येवः कुसुमप्रसूतिसमये यस्या भवत्युत्सवः सेयं याति शकुन्तलापतिगृहम् सर्वैरनुज्ञायताम् अस्मान् साधु विचिन्त उच्चैः कुलं चात्मनः त्वय्यस्याः कथमप्यबान्धव कृताम् स्नेहप्रवृत्तिं च ताम् सामान्यप्रतिपत्तिपूर्वकमियम् दारेषु दृश्या त्वया भाग्यायत्तमतः परं न खलु तत् वाच्यं वधूवन्धुभिः रे रे चातक सावधान मनसा मित्रक्षणं श्रूयताम् अम्भोदा बहवो हि सन्ति गगने सर्वेऽपि नैतादृशाः केचिद्वृष्टिभिरार्द्रयन्ति वसुधां गर्जन्ति केचिद यं यं पश्यसि तस्य तस्य पुरतो मा ब्रूहि दीनं वचः रसैः रुद्रैश्चिन्ना यमनसभलागः शिखरिणी नना नन अनाघ्रातं पुष्पं किसलयमलूनं कररुहैः अनाबिद्धं रत्नं मधुनवमनास्वादितरसं अखण्डं पुण्यानां फलमिव च तद् न जाने भोक्तारम् कमिह समुपस्थास्यति विधिः विजेतव्यालङ्का चरणतरणीयो जलनिधिः विपक्षः पौलस्त्यः रणभुवि सहायाश्च कपयः पदातिर्मर्त्योऽसौ राक्षसकुलम् क्रियासिद्धिः स सत्वे भवति महतां नोपकरणे इयं गेहे लक्ष्मी रियममृतवर्तिर्नयनयोः असावस्याः स्पर्शो वपुषि बहलश्चन्दनरसः अयं बाहुः कण्ठे शिशिरमशृणो मौक्तिकसरः किमस्या न प्रेयो यदि परमसह्यस्तु विरः क्वचिद् भूमौ शय्या क्वचिदपि च पर्यङ्कशयनं क्वचिच्छाकाहारः क्वचिदपि च शाल्योदनरुचिः क्वचित् कण्ठाधारी क्वचिदपि च दिव्याम्बरधरो मनस्वीकार्यार्थी न गणयति दुःखम् न च सुखम् त्रयेण त्रिमुनियति युता स्रग्धरा कीर्तितेयम् या सृष्टिः स्रष्टुराद्या वहति विधिहुतं या ह च होत्री ये द्वे कालं विधत्तः श्रुतिविषयगुणा या स्थिता व्याप्य विश्वम् यामाहु माहुः सर्वबीजप्रकृतिरिति यया प्राणिनः प्राणवन्तः प्रत्यक्षाभिः प्रपन्नस्तनुभिरवतु अस्ताभिरष्टाभिरीशः ग्रीवाभङ्गाभिरामम् मुहुरनुपतति स्यन्दने दत्तदृष्टिः पश्चार्धेन प्रविष्टः शरपतन भूयसा पूर्वकायम् दर्भैरर्धावलीढैः वलीढैः श्रम विवृतमुखभ्रंशिभिः किर्णवर्त्मा पश्योदग्रप्लुतत्वात् वियति बहुतरम् स्तोकमुर्व्याम् प्रयाति शार्दूली स्नेह गर्भम् मुकुलितनयनम् लेढी शावं हरिण्याः बन्धुप्रीत्या शिखण्डी तिरयति पणिनामातपम् कीर्णबर्हः सिंही रक्षत्यपत्यम् स्वमिव कलभकम् निर्गतायाम करिण्याम् मैत्या येषां निवासे गहनगिरिदरी शायिनस्ते जयन्ती रयिश्चतुर्भिर्युता स्रग्णी सम्मता भाति मे भारतं भाति मे भारतम् संस्कृतं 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 पाहि मां पाहि मां पाहि मां पाहि माम् अच्युतं केशवं रामनारायणं कृष्णदामोदरं वासुदेवं हरिं श्रीधरं माधवं गोपिकावल्लभम् जानकी नायकम् रामचन्द्रं भजे यो रणे युध्यते निर्भरम् निर्भयः त्यागिता यस्य सर्वस्वदानावधिः तं नरं वीक्ष्य लक्ष्मीर्यशः स्रग्णी नूनमभ्येति सत्कीर्तिशुक्लांशुका कुञ्चितैः कुन्तलैर्भ्राजमानानम् रत्नमौलिं लसत्कुण्डलं गण्डयोः हारकेयूरकं कङ्कण प्रोज्ज्वलम् श्यामलं तं भजे वेदभाभासितं सत्कलालासितं लासितं भारतीवल्लकी सौहित्यभू भारती वल्लकी झङ्कृतैर्झङ्कृतम् भूतले भाति मे नारतं भारतम् अनन्तरो दीरितलक्ष्मभाजौ पादौ यदीया उपजातयस्ताः गतेऽर्धरात्रे परिमन्द मन्दम् गर्जन्ति यत् प्रावृषिकालमेघाः अपश्यती वत्समिवेन्दुबिम्बम् तच्छर्वरी करोति तमध्वरे विश्वजितिक्षितीशम् निःशेष विश्राणित कोश जातम् विद्यो कौत्सः प्रपेदे वर्तन्तु शिष्यः येषां न विद्या न तपो न दानं ज्ञानं न शीलं न गुणो न धर्मः ते मर्त्यलोके भुवि भारभूता मनुष्यरूपेण मृगाश्चरन्ति अस्त्युत्तरस्याम् दिशि देवतात्मा हिमालयो नाम नगाधिराजः पूर्वापरौ तोयनिधिगाह्य स्थितः पृथिव्या इव मानदण्डः यतौ तु वंशस्थमुदीरितं जरौ भवन्ति नम्रास्तरवः फलोद्गमैः नवाम्बुभिर्दूरबिलम् विनोघनाः अनुद्धता सत्पुरुषा समृद्धिभिः स्वभाव एवैश परोपकारिणाम् तथा समक्षं दहता मनोभवं पिना किना भग्नमनोरथा सती निनिन्दरूपं हृदयेन पार्वती प्रियेषु सौभाग्यफला हि चारुता श्रियः कुरूणामधिपस्य पालनीम् प्रजासुवृत्तिं यमयुङ्क्त वेदितुम् सवर्णिलिङ्गी विदितः समाययौ युधिष्ठिरं द्वैतवने वनेचरः व्रजन्ति ते मूढधियः पराभवं भवन्ति मायाविषु येन मायिनः प्रविश्य हि घ्नन्ति शठास्तथाविधान् असंवृताङ्गान् निशिता इवेशवः मदेकपुत्रा जननी जरातुरा नवप्रसूतिर्वरटा तपस्विनी गतिस्तयोरेश जनस्तमर्दयन् अहो विधे त्वां करुणारुणद्धि नवालता वा गन्धवहेन चुम्बिता करम्बिताङ्गी मकरन्दशीकरै दृशा नृपेण स्मितशोभि कुड्मला दरा दराभ्यां पपे। वसन्ततिलका तभ जा जगौग नाना नान काव्यं करोमि नहि चारुतरं करोमि यत्नात् करोमि यदि चारुतरं करोमि भूपालमौलिमणि रञ्जितपादपीठ हे कवयामि वयामि यामि रात्रिर्गमिष्यति भविष्यति सुप्रभातम् भास्वानुदेश्यति हसिष्यति पङ्कजश्रीः इत्थं विचिन्तयति कोशगते द्विरेफे हा हन्त नलिनीम् गज उज्जहार निन्दन्तु नीतिनिपुणाः यदि वा स्तुवन्तु लक्ष्मी समाविशतु गच्छतु वा यथेष्टम् अद्यैव वा मरणमस्तु युगान्तरे वा न्याय्यात्पथः प्रविचलन्ति पदं न धीराः लाङ्गूलचालनमधश्च चरणावपातम् भूमौ निपत्यवदनो दरदर्शनं च श्वापिण्डदस्य कुरुते गजपुङ्गवस्तु धीरं विलोकयति चाटुसतैश्च भुङ्क्ते आदाय मांसमखिलं स्तनवर्यमङ्गात् मां मुञ्च वा गुरिक याहि हि कुरु प्रसादम् अद्यापि घासकवलग्रसनानभिज्ञः मन्मार्गवीक्षणपरस्तनयो मदीयः